अत्र मम पृष्ठतः ऐलाण्ड् इति पदार्थः वर्तते। ऐलाण्ड् इति आङ्ग्लभाषायाम् उच्यते। तस्य संस्कृते किं नाम इति अहं न जानामि। भवन्तः जानन्ति चेत् कमेण्ट् सेक्षन् मध्ये ज्ञापयन्तु। पश्यन्तु, अस्य तात्पर्यं किम् इत्युक्तौ, वयं संस्कृतभाषां सरलतया भाषामहे इति विश्वसिमः। यद्यपि तथापि केषाञ्चन पदानां ज्ञानम् अस्माकं न भवत्येव। वोकाबुलरि इति उच्यते किल, पदज्ञानं। तत् व्युत्पत्तिः इति उच्यते। व्युत्पत्तिः नाम पदपदार्थसङ्गतिज्ञानमिति ज्येष्ठाः वदन्ति। किन्तु सारल्यं, सरलतया भाषणसामर्थ्यम् एवं पदज्ञानम्, अनयोः कश्चन भेदः वर्तते एव। कदाचित् सरलतया भाषितुं शक्नुमः, किन्तु पदानि न जानीमः अपि। इत्यतः ज्ञातैः पदैः कथञ्चित् मेनेज् कर्तव्यं। पश्यतु, इदानीं मेनेज् कर्तव्यमिति वदामि। अस्य संस्कृते किं वक्तव्यं न ज्ञायते। कदाचित् वेगेन भाषामहे चेत् एवं श्रमः भवति। यद्यपि तथापि भाषणं तु अस्माभिः न परित्यक्तव्यं, न वा न्यूनीकर्तव्यं। कुतः? सततं भाषणेनैव किं भवति, स्पाण्टेनिटि इति उच्यते। पश्यन्तु, स्पाण्टेनिटि शब्दस्य कोऽर्थः न ज्ञायते, किन्तु तत् डेवलप् भवति, तद् वर्धितं भवति। इत्येवं रीत्या अस्माभिः सततम् अभ्यासः क्रियते चेत् अभ्यासेन तत् स्पाण्टेनिटि वर्धते। नो चेत् किं भवति, यावतां पदानाम् उपयोगः अपेक्षितः, सर्वेषां पदानां ज्ञानानन्तरमेव अस्माभिः भाषणम् आरभ्यते इति तु वक्तुं न शक्यते किल। कस्याञ्चिदपि भाषायां तथा नास्ति। इदानीं तमिळ्भाषया अहं वदामि, मातृभाषा मम तमिळ्भाषा। तमिळ्भाषया वदामि चेदपि तावन्ति पदानि अस्माभिः न ज्ञायन्ते। ज्ञातान्यपि पदानि झटिति न स्फुरन्ति। स्फूर्तिः इति वक्तुं शक्यते कदाचित् स्पाण्टेनिटि इत्यस्य। कुतः? सामान्यः लौकिकः जनः अत्यन्तं बहु सामान्यस्तरे यः वर्तते, क्षीरविक्रेता इति चिन्तयामः, अथवा शाकाविक्रेता, सोऽपि किं वदति, श्वः अहं लीव् स्वीकरोमि इति वदति। तमिळ्भाषायां विडुमुरे इति शब्दः वर्तते, किन्तु न उपयुङ्क्ते। अहं लीव् स्वीकरोमि इति वदति। एवं रीत्या बहूनि पदानि अस्माभिः स्वभाषासु एव न ज्ञायन्ते। ज्ञातान्यपि पदानि सततं न उपयुज्यन्ते। इति स्थिते संस्कृतभाषायां सः सङ्कोचः अस्माभिः न कर्तव्यः। क्वचित् पदज्ञानं नास्ति चेदपि इतरभाषातः तत् पदम् उपयुज्य सः पदार्थः इति उच्यते। इदानीं यथा मया ऐलाण्ड् इति पदार्थः वर्तते मम पृष्ठतः इति उक्तं। तस्य पदार्थस्य वाचकं पदं संस्कृतभाषायां किमिति न ज्ञायते चेत् कः क्लेशः? तत् परस्पर एवं रीत्या विपरिवर्तनेन, इत्युक्तौ अहं स्पाण्टेनिटि कृते अभ्यासं ददामि। भवन्तः तस्य पदार्थस्य पदानि अन्विष्य चित्वा कमेण्ट् सेक्षन् मध्ये स्थापयन्ति चेत् परस्परं भावयन्तः श्रेयः परमवाप्स्यत इति रीत्या परस्पर अभिवृद्धिः अस्माकं भवति इति निवेदयन् अहम् अग्रिम वीडियो मध्ये भवतां मेलनं करोमि।